श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। ननन्द दृष्ट्वा च सतान् स्वरूपान् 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 नानागुणानात्मगुणानुरूपान् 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 विद्योतमानान् सतदानुरूपान् विद्योतमानान् सतदानुरूपान् विद्योतमानान् सतदानुरूपान् विद्योतमानान् सतदानुरूपान् ददर्श काञ्चिश्च पुनर्विरूपान् ददर्श काञ्चिश्च पुनर्विरूपान् ददर्श काञ्चिश्च पुनर्विरूपान् ददर्श काञ्चिश्च पुनर्विरूपान् ननन्द दृष्ट्वा च सतान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् सतदानुरूपान् ददर्श काञ्चिश्च पुनर्विरूपान् ततो वरार्हा सुविशुद्धभावाः ततो वरार्हा सुविशुद्धभावाः ततो वरार्हा सुविशुद्धभावाः ततो वरार्हा सुविशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः तेषां स्त्रियस्तत्र महानुभावाः तेषां स्त्रियस्तत्र महानुभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः प्रियेषु पानेषु च सक्तभावाः प्रियेषु पानेषु च सक्तभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुप्रभावाः ददर्श तारा इव सुप्रभावाः ददर्श तारा इव सुप्रभावाः ददर्श तारा इव सुप्रभावाः ततो वरार्हा सुविशुद्धभावाः तेषां श्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुप्रभावाः श्रिया ज्वलन्ति स्त्रपयोपगूढाः श्रिया ज्वलन्ति स्त्रपयोपगूढाः श्रिया ज्वलन्ति स्त्रपयोपगूढाः श्रिया ज्वलन्ति स्त्रपयोपगूढाः निशीथकाले रमणोपगूढाः निशीथकाले रमणोपगूढाः निशीथकाले रमणोपगूढाः निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यथा विहङ्गा कुसुमोपगूढाः यथा विहङ्गा कुसुमोपगूढाः यथा विहङ्गा कुसुमोपगूढाः यथा विहङ्गा कुसुमोपगूढाः श्रिया ज्वलन्ति स्त्रपयोपगूढाः निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढाः यथा विहङ्गा कुसुमोपगूढाः अन्या पुनर्हर्म्यतलोपविष्टाः अन्या पुनर्हर्म्यतलोपविष्टाः अन्या पुनर्हर्म्यतलोपविष्टाः अन्या पुनर्हर्म्यतलोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः
भर्तुप्रिया धर्मपरा निविष्टाः भर्तुप्रिया धर्मपरा निविष्टाः भर्तुप्रिया धर्मपरा निविष्टाः भर्तुप्रिया धर्मपरा निविष्टाः ददर्श धीमान् मदनाभिविष्टाः ददर्श धीमान् मदनाभिविष्टाः ददर्श धीमान् मदनाभिविष्टाः ददर्श धीमान् मदनाभिविष्टाः अन्या पुनर्हर्म्यतरोपविष्टाः तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुप्रिया धर्मपरा निविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृता काञ्चन राजिवर्णाः अप्रावृता काञ्चन राजिवर्णाः अप्रावृता काञ्चन राजिवर्णाः अप्रावृता काञ्चन राजिवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः काचित् पराद्या सपनीयवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः काचित् पराद्या सपनीयवर्णाः पुनश्च काश्चित् शशलक्ष्मवर्णाः पुनश्च काचित् शशलक्ष्मवर्णाः पुनश्च काश्चित् शशलक्ष्मवर्णाः पुनश्च काचित् शशलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः अप्रावृता काञ्चन राजिवर्णाः काचित् पराद्या सपनीयवर्णाः पुनश्च काचित् शशलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् ततः प्रियान् प्राप्य मनोभिरामान् ततः प्रियान् प्राप्य मनोभिरामान् ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता सममीक्ष्य रामाः सुप्रीतियुक्ता ससमीक्ष्य रामाः सुप्रीतियुक्ता प्रसमीक्ष्य रामाः सुप्रीतियुक्ता प्रसमीक्ष्य रामाः गृहेषु हृष्टाः परमाभिरामाः गृहेषु हृष्टा परमाभिरामाः गृहेषु हृष्टाः परमाभिरामाः गृहेषु हृष्टा परमाभिरामाः हरिप्रवीरः सददर्श रामाः हरिप्रवीरः सददर्श रामाः हरिप्रवीरः सददर्श रामाः हरिप्रवीरः सददर्श रामाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता प्रसमीक्ष्य रामाः गृहेषु हृष्टा परमाभिरामाः हरिप्रवीरः सददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः विभूषणानां च ददर्शमालाः विभूषणानां च ददर्शमालाः विभूषणानां च ददर्शमालाः शतह्रदानामिव चारुमालाः शतह्रदानामिव चारुमालाः शतह्रदानामिव चारुमालाः शतह्रदानामिव चारुमालाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतह्रदानामिव चारुमालाः न त्वेव
त्वेव सीतां परमाभिजातां न त्वेव सीतां परमाभिजातां न त्वेव सीतां परमाभिजातां न त्वेव सीतां परमाभिजातां पथि स्थिते राजकुले प्रजातां परिस्थिते राजकुले प्रजातां पथि स्थिते राजकुले प्रजातां परिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां लतां प्रफुल्लामिव साधुजातां लतां प्रफुल्लामिव साधुजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वी मनसाभिजातां ददर्श तन्वी मनसाभिजातां ददर्श तन्वी मनसाभिजातां ददर्श तन्वी मनसाभिजातां न त्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वी मनसाभिजातां सनातने वत्मनि सन्निविष्टां सनातने वत्मनि सन्निविष्टां सनातने वत्मनि सन्निविष्टां सनातने वत्मनि सन्निविष्टां रामे क्षणां तां मदनाभिविष्टां रामे क्षणां तां मदनाभिविष्टां रामे क्षणां तां मदनाभिविष्टां रामे क्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टां सनातने वत्मनि सन्निविष्टां रामे क्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसृतास्त्रकण्ठीं उष्णार्दितां सानुसृतास्त्रकण्ठीम् उष्णार्दितां सानुसृतास्त्रकण्ठीं उष्णार्दितां सानुसृतास्त्रकण्ठीम् पुरा वरार्होत्तमनिष्ककण्ठीं पुरावरार्होतमनिष्ककण्ठीम् पुरा वरार्होत्तमनिष्ककण्ठीं पुरावरार्होतमनिष्ककण्ठीम् सुजातपक्ष्माम् अभिरक्तकण्ठीं सुजातपक्ष्माम् अभिरक्तकण्ठीम् सुजातपक्ष्माम् अभिरक्तकण्ठीं सुजातपक्ष्माम् अभिरक्तकण्ठीम् वने प्रनृत्तामिव नीलकण्ठीं वने प्रवृत्तामिव नीलकण्ठीम् वने प्रनृत्तामिव नीलकण्ठीं वने प्रवृत्तामिव नीलकण्ठीम् उष्णार्दितां सानुसृतास्त्रकण्ठीम् पुरावरार्होतमनिष्ककण्ठीम् सुजातपक्ष्माम् अभिरक्तकण्ठीम् वने प्रणृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखाम् अव्यक्तरेखामिव चन्द्ररेखाम् अव्यक्तरेखामिव चन्द्ररेखाम् अव्यक्तरेखामिव चन्द्ररेखाम् पां सुप्रदिग्धामिव हेमरेखाम् पां सुप्रदिग्धामिव हेमरेखाम् पां सुप्रदिग्धामिव हेमरेखाम् पां सुप्रदिग्धामिव हेमरेखाम् शतप्ररूढामिव बाणरेखाम् शतप्ररूढामिव बाणरेखाम् शतप्ररूढामिव बाणरेखाम् शतप्ररूढामिव बाणरेखाम् वायुप्रभिन्नामिव मेघरेखाम् वायुप्रभिन्नामिव मेघरेखाम् वायुप्रभिन्नामिव मेघरेखाम् वायुप्रभिन्नामिव मेघरेखाम् अव्यक्तरेखामिव चन्द्ररेखाम् पां सुप्रदिग्धामिव हेमरेखाम् शतप्ररूढामिव बाणरेखाम् वायुप्रभिन्नामिव मेघरेखाम् सीतामपश्यन्मनुजेश्वरस्य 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 रामस्य पत्नी वदताम्बरस्य रामस्य पत्नी वदताम्बरस्य रामस्य पत्नी वदताम्बरस्य
वरस्य रामस्य पत्नी वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य बभूव दुःखाभिहतश्चिरस्य बभूव दुःखाभिहतश्चिरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य प्लवङ्गमो मन्द इवाचिरस्य प्लवङ्गमो मन्द इवाचिरस्य प्लवङ्गमो मन्द इवाचिरस्य सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नी वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे भवनविजयो नाम पञ्चमः सर्गः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः